परमात्मने नमः। अथ श्री विष्णु सहस्रनाम स्तोत्रम्। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायनुवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनः पुनरेवाभ्यभासत। युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कर्मचन्तः प्राप्नुयुर्मानवः शुभं। को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभु देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषा सततोत्थितः। तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यञ्च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवैरेच्चन्नरः सदा। परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं। दैवतं देवतानां च भूतानां च यो व्ययः पिता यतः सर्वाणि भूतानि भवन्त्यादियुगागमे। यस्मिंश्च प्रलयं यान्ति पुनरेव युगच्छये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्य भवत्प्रभुः भूतकृद्भूत भृद्भावो भूतात्मा भूतभावनः। भूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्यया पुरुषा साक्षी क्षेत्रज्ञो अक्षरेव च। योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः। सर्वः शर्वः शिवः अस्थाणुर्भूतादिर्निधरव्ययः सम्भवो भावनो भरता प्रभवः प्रभुरीश्वरः। स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः। अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभो अमरप्रभुः विश्वकर्मा। मनुस्तुष्टास्तविष्टास्तविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः। प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परमम्। ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः। अनुत्तमो दुराधर्षः कृतज्ञः कृतरात्मवान्। सुरेशः शरणं शर्म विश्वरेतः प्रजाभवः। अहं संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः। अजा सर्वेश्वरः सिद्धः सिद्धि सर्वाद्रच्युतः। वृषा कपिरमेयात्मा सर्वयोगविनिश्रितः। वसुर्वसुमनः सत्यः समात्मा संमितः समः। अमोघा पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिशुचिभ्रवाः।
अमृता शाश्वतः स्थाणुर्वरारोहो महातपः सर्वगा सर्वविद्वाविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदङ्गो वेदांगो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दयश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनपो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघा शुभ्ररुर्जितः अतीन्द्रः संग्रहः सर्गो भूतात्मा नियमो यमः वेद्यो वैद्या सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादितिः अनिर्देश वपुः श्रीमान् मे आत्मा महादृधिक महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धा सुरानंदो गोविंदो गोविन्दाम्पतिः मरीचिर्धर्मनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभा प्रजापतिः अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धीमान् स्थिरः अजो दुर्मर्षः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो अन्मिषास्त्रगवी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षा सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः अह संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वभृग्विभुः सत्कर्ता सत्कृतः साधुर्जन्नुनारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्टा शिष्टकृच्छुचिः सिद्धार्थः सिद्धसंकल्पः सिद्धिदाः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः शुद्धसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः वेनैकरूपो बृहद्रूपः श्रीविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः श्रद्धा रुद्धा स्पष्टाक्षरो मंत्रश्चंद्राशुर्भास्करद्युतिः अमृतां शुद्धौ भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्य भवन्नाथः पवनः पावनो नलः कामः कामकृत्क्रान्तः कामः कामप्रदः प्रभुः युगादिकृद्युगावरतो नैकमायो महाशनः अदृश्यो अव्यक्तरूपश्च सहस्रजनन्तजित इष्टो विशिष्टा विशिष्टेष्टा शिखण्डेन सुवर्णहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितः प्राणः प्रणादो वासवानुजः अपां निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुर्राजदेवः पुरन्दरः अशोकस्तारणास्तारः शूरः शौर्यजनेश्वरः अनुकूलः सतावर्तः पद्मे पद्मनिषिनिभीक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत महार्धिवृद्धो वृद्धात्मा महाक्षो गरुणध्वजः अतुला शर्भो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मिताशनः उद्भवः क्षोभणो देवः स्त्रीगर्भः परमेश्वरः कारणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्धी परमस्पष्टस्तुष्टा पुष्टा सुवीक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमता श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः प्रवृद्धुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः अस्थावरस्थाणो प्रमाणं बीजमव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः
अनिर्विण्णः अस्तविष्णो विष्ठो अभूर्धर्मो यूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमा क्षामा समीहनः यज्ञ यज्ञो महेजश्च क्रतुसत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहत मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुब्धर्मगृद्धर्मी सदसक्षा सदसक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवोशो देवभृद्गुरुः उत्तरो गोपतिर्गोमा ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो अमृतपः सोमः पुरुजित्पुरुषोत्तमः विनयो जयः सत्यसन्धो दाशारः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमितविक्रमः अम्भो निधिरदन्तात्मा महोदधीशयोऽन्तकः अजो महारः स्वाभाव्यो जितामित्रा प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्म त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गाकृतान्तकृत महावराहो गोविन्दः सुसेनः कनकाङ्गदी गुह्यो गर्वीरो गर्गहनो गुप्तशक्रगदाधरः वेधा स्वांगो जितः कृष्णो दृढ़संकर्षणोच्युतः वर्णो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगहानन्दी वनमाली हिलाधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतस्तमः सुधन्वाखण्डपरुषुर्दारुणो द्रोणप्रदः दिविस्पृक्सर्व दृग्व्यासो वाचस्पतिर्योनिजः त्रिसामा सामगः साम निर्वाणं वेशजं विसक संन्यासकृच्छमा शांतो निष्ठा शांतिपरायणं शुभांगः शांतिदः स्रष्टा कुमुदा कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवच्छा श्रीवासा श्रीपति श्रीमतांबरः श्रीदा श्रीशा श्रीनिवासा श्रीनिधि श्रीविभावनः श्रीधरा श्रीकरः श्रेया श्रीमान् लोकत्रयाश्रयः स्वच्छा स्वंगा सतानंदो नंदिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्च संशयः उदीर्णः सर्वतश्चक्षुर्निशा शाश्वत स्थितः स्थिराभूषयो भूषणो भूतिर्विशोकाशोकनाशनः अर्चिस्मानर्चितः कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो अप्रतिरथः प्रद्युम्नो अमितविक्रमः कालनेमिनिः वीरः शौरी शूरसने जनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवा कामपाला कामी कांता कृतागमः अनिर्देश्य वपुर्विष्णुर्वीरो अनंतो धनंजयः ब्राह्मणो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिः स्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदाः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कीर्तिः सत्ता सद्भृतिः सत्परायणः शूरसेनो यदुश्रेष्ठा सरसन्निवासा सुव्यामुनः भूतावासो वासुदेवः सर्वासुनिलयो अनलः दर्पः दर्पदो दृप्तो दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिर्मूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एको नैका सवाकः किं यत्पदमनोत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांगश्चंदनांगदी वीरः विषमाशून्यो घृतासीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक सुमोधा मेधजो धन्यः सप्तमेधाधराधरः तेजो वृषो द्युतिधरः सर्वशस्त्रभृतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृंगो गदाग्रजः
चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भीव चतुर्वेद वेदैकपात समावर्तो निवृत्तात्मा दुर्जयो दुरितिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहः शुभांगो लोकसारंगः सुतंतु स्तंतु वर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवा सुंदरः सुंदोरंजनाभा रत्ननाभा सुलोचनः अर्को वाजसनः श्रृंगी जयंता सर्वविजयी सुवर्णबिंदुरक्षोभ्यः सर्वव्यागी वागीश्वरेश्वरः महाहदो महागर्तो महाभूतो महानिधिः कुमुदः कुंदरः कुंदः पर्जन्यः पावनो नीलः अमृताशो अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभा सुलता सिद्धा शत्रुजिच्छत्रुतापनः न्यग्रोधोदुम्बरो अश्वत्थश्चारूरान्द्रविशूदनः सहस्रार्थी सप्तजिह्वा सप्तैधा सप्तवाहनः अमूर्तिरनघो अचिन्त्यो भयकृद्भयनाशनः अणर्बृहत्कृशः स्थूलो गुणधन्निर्गुणो महान् आधृतः स्वधृतः स्वास्यः प्राग्वंशो वंशवर्धनः भारभृत् कथतो योगी योगीशा सर्वकामदः आश्रमः श्रमणः श्यामः क्षामः सुपर्णो वायुवाहनः धनुर्धरो नद्धनुर्वेदो दण्डो दमयिता दमः अपराजिताः सर्वसहो नियंता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राया प्रियार्हो अहं प्रियकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिर्हुत भुग्भृभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनंतो हितभुग्भोक्ता सुखदो नैकदो गृजः अनिर्विणः सदामर्षि लोकाधिष्ठानमुद्भूतः सनातनतमः कपिलः कपिरश्रप्यः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुंडली चक्री विक्रमे उर्जितशासनः शब्दातिगा शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः छमिणाम्बरः विद्वत्तमो भीतभायाः भीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दृश्चित्कृतः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः संतो जीवनः परिवस्थितः अनंतरूपो अनंतश्रीर्विचमन् अनंतमन्युर्भयापहः अनादिभूर्भो चतुरस्थो गभीरात्मा विदुषो व्यादिशो दिशः अनादिभूर्भो लक्ष्मी सुवीरो रुचिरांगदः जननो जन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासा प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभित् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञकृद्यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृद्यज्ञ गुहमन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नंदना स्रष्टा क्षितीशा पापनाशनः शंखभृन्नंदकी चक्री सारंगन्वा गदाधरः रथांगपाणिरक्षोभ्यः सर्वप्रहरणायुधः ओम सर्वप्रहरणायुधः ओम नमः।